गणादीं पूर्वमुच्चार्य वर्णदीं सदनन्तरं अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तवमनुस्वरूपं गकारो पूर्वरूपम् आकारो मध्यमरूपम् अनुस्वराश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहितसन्धिः सैषा गणेशविद्या गणकऋषि निच्युद्गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रथं च वरदं हस्ते विभ्रामूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं। स्वामी पादाల దగ్గర పుష్పం వేయండి। आदिर्भूतांग सुष्यादो प्रकृते पुरुषत्परम एवं ध्यायतियो नित्यं सयोगी योगिना वरः। రెండు చేతులు జోడించి చేతులు పైకెత్తి దండం పెట్టుకోండి। नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्न विनाशिने शिवसुताय श्री वरदमूर्तये